श्रीगणेशाय नमः। अभिघ्नमस्तु। सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुगणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि जः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नतस्य न जायते। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मंगलं भवन्तु। ओम गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री बटुक भैरव कवच। ओम बटुक भैरव कवचस्य बृहदारण्यकरोषिः अनुष्टुप् छन्दः श्री बटुक भैरव देवता बं अष्टबाहुमिति बीजं क्लीं शक्तिः ममाभीष्ट सिद्धये बटुक भैरव कवच पठने विनियोगः। ओं बां रुद्राय अंगुष्ठाभ्यां नमः। ओं बीं शिखिसखाय तर्जनीभ्यां स्वाहा। ओं बुं शिवाय मध्यमाभ्यां वषट्। ओं वैं त्रिशूलेन अनामिकाभ्यां हुं। ओं बं ब्रह्मणे कनिष्ठाभ्यां वषट्। ओं वः त्रिपुरान्तकाय करतलकरपुष्टाभ्यां फट्। अस्त्राय फट् एवमङ्गन्यासः। ध्यानः ध्यानं तस्य प्रवक्ष्यामि यथा ध्यात्वा पठे नरः शुद्धस्फटिकसङ्काशं सहस्रादित्यवर्चसं नीलाजिमुतसङ्काशं नीलाञ्जनसमप्रभम् अष्टबाहुं त्रिनयनं चतुर्बाहो द्विबाहुकं द्रष्टाकराळवदनं नुपुररावसङ्कुलं भुजङ्गमेखलं देवमग्न्यं वर्णशिरोरुहं दिगम्बरं कुमारीशं बटुकाख्यं महाबलं खट्वाङ्गमसिपाशं च शूलं दक्षिणभागतः डमरुं च कपालं च वरदं भुजं तथा आत्मवर्णसमोपेतं सारमेयसमन्वितं ध्यात्वा जपेषु सन्तुष्टः सर्वकामानवाप्नुयात्। भैरवं मूर्ध्नि विन्यस्य ललाटे भीमदर्शनं नेत्रयोर्भूतहननं सारमेयानृगं भ्रुवेः कर्णयो भूतनाथं च प्रेतवाहं कपलयोः नासापुटौ स्थयोश्चैव भस्माङ्गसर्पभूषणम् अनादिनाथमास्य च शक्तिहस्तं गले न्यस्यति स्कन्दयो दैत्यशमनं बाहोरतुलतेजसं पाणिकपालिनं न्यस्य स्तनयोः कामचारिणम् उदरे च सदा तुष्टं क्षेत्रेशं पार्श्वयोस्तथा क्षेत्रपालं पृष्ठदेशे क्षेत्रेज्ञं नाभिदेशके पापघोनाशनं कट्यां बटुकं लिङ्गदेशके गुदे रक्षाकरं न्यस्य तथार्धो रक्तलोचनं जान्वस्तु घुर्घुरारावं जङ्घयो रक्तपाणिनं गुल्फयोः पादुकाच्छिदं पादपृष्ठे सुरेश्वरम् आपादमस्तकं चैव आपादोद्धारकं न्यस्यति पूर्वे डमरुहस्तं च दक्षिणे दण्डधारिणं खड्गहस्तं पश्चिमायं घण्टावादिनमुत्तरे आग्नेय्यामग्निवर्णं च नैऋत्यां च दिगम्बरं वायव्यां सर्वभूतस्थ मैशान्यं चाष्टसिद्धिदम् ऊर्ध्वखेचारिणं न्यस्य पाताले रौद्ररूपिणम् एवं न्यस्य स्वदेहे च षडङ्गेषु ततो न्यस्यति हृदये भूतनाथाय आदिनाथाय मूर्धनि आनन्दपदपूर्वाय
नाथायाथ शिखासु च सिद्धसावरनाथाय विन्यसे नेत्रयोस्तथा श्रीसदानन्दनाथाय अस्त्रे चैव प्रयोजयेत् एवं न्यासविधिं कृत्वा साक्षाद्रुद्रो भवे नरः इति श्रीबटुकभैरवकवचसम्पूर्णं शान्तिः शान्तिः शान्तिः।